श्री गणपती अथर्वशीर्ष. ओम नमस्ते गणपतये. त्वमेव प्रत्यक्षं तत्त्वम् असि. त्वमेव केवलं कर्तासि. त्वमेव केवलं धर्तासि. त्वमेव केवलं हर्तासि. त्वमेव सर्वं खल्विदं ब्रह्मासि. त्वं साक्षादात्मासि नित्यं. ऋतं वच्मि सत्यं वच्मि. अवत्वं माम् अवभक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवादरातात् सर्वतो मा पाहि पाहि सम्मन्तात्. त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः. त्वं सच्चिदानन्दा द्वितीयोऽसि. त्वं प्रत्यक्षं ब्रह्मासि. त्वं ज्ञानमयो विज्ञानमयोऽसि. सर्वजगदिदं त्वत्तो जायते. सर्वजगदिदं त्वत्तस्तिष्ठति. सर्वजगदिदं त्वयि लयमीक्षति. सर्वजगदिदं त्वयि प्रत्येति. त्वं भूमिरापो नलो नीलो नभः. त्वं चत्वारि वाग्भटानि. त्वं गुणत्रयातीतः. त्वम् अवस्थात्रयातीतः. त्वं देहत्रयातीतः. त्वं कालत्रयातीतः. त्वं मूलाधारस्थितोऽसि नित्यं. त्वं शक्तित्रयात्मकः. त्वां योगिनो ध्यायन्ति नित्यं. त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूभुवस्वरं गणादिं पूर्वमुच्चार्य वर्णादीतदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसीतं तारेण रुद्धम्. एतत् तव मनुस्वरूपं. गकारः पूर्वरूपम्. अकारो मध्यमरूपम्. अनुस्वार शान्तरूपम्. बिन्दुर उत्तररूपम्. नादः सन्तान् संहिता सन्ति. सैषा गणेशविद्या गणकऋषि निच्छ्रुतगायत्री छन्दः गणपतिर्देवता. ॐ गं गणपतये नमः. एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्. एकदन्तं चतुर्हस्तं पाशम् अङ्कुशधारणं रथं च वरदं हस्तै बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणपूजितम् आविर्भूतं च सृष्टादौ प्रकृते पुरुषात् परम्. एवं ध्यायति यो नित्यं स योगी योगिनां वरः. नमो व्रातपतये नमो गणपतये नमः प्रमथपतये. नमस्ते स्थूलम्बोदरा एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवर्धमूर्तये नमो नमः. श्री स्वामी समर्थ.